ओम श्री गणेशाय नमः। अथ श्री गणपत्यथर्वशीर्षम्। हरिः ओम नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हर्तासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात् अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः। त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दाद्वितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते। सर्वं जगदिदं त्वत्तस्तिष्ठति। सर्वं जगदिदं त्वयि लयमेष्यति। सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः। त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः। त्वमवस्थात्रयातीतः। त्वं देहत्रयातीतः। त्वं कालत्रयातीतः। त्वं मूलाधारस्थितोऽसि नित्यं। त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धाननं मूषकध्वजम् रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अथ श्री हरिद्रा गणेश कवचम्। ईश्वर उवाच शृणु वक्ष्यामि कवचम् सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात्। अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः। गणाक्रीडो नेत्रयुग्मं नासायां गणनायकः। गणक्रीडान्वितः पातु वदने सर्वसिद्धये। जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा। विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि। गणानां नायकः पातु बाहुयुग्मं सदा मम। विघ्नकर्ता च युदरे विघ्नहर्ता च लिङ्गके। गजवक्त्रः कटिदेशे एकदन्तो नितम्बके। लम्बोदरः सदा पातु
गुह्यदेशे ममारुणः व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्ये रसदालापैर्यत्रायुर्व्ययतामि यात् श्री एकदन्त शरणागते स्तोत्र। श्री गणेशाय नमः। देवर्षय ऊचुः सदात्मरूपं सकलादिभूतं ममायिनं सोऽहमचिन्त्य बोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रूपमयं गणेशमभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य दरं स्वदेस्थं तमेकदन्तं शरणं व्रजामः। समाधिसंस्थं हृदि योगिनां यं प्रकाशरूपेण विभातमेतं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विलासयुक्तां प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजामः। त्वदीयवीर्येण समर्थभूता स्वमायया संरचितं च विश्वं तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजामः। स्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमत्यन्तमजं त्रिसंस्थं तमेकदन्तं शरणं व्रजामः। ततः स्वया प्रेरितनादकेन सुसुप्तिसंज्ञं रचितं जगद्वै समानरूपं युवयत्र संस्थं तमेकदन्तं शरणं व्रजामः। तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तं अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं स्वसात्विकं स्वप्नमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः। तदेव स्वप्नं तपसा गणेश सुसिद्धरूपं विविधं बभूव सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया तेन त्वया हृदि स्थं तथा सुसृष्टं जगदंशरूपं विभिन्न जाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजामः। तदेव जाग्रद्रजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजामः। तदेव सृष्ट्वा प्रकृतिस्वभावात् तदन्तरे त्वं च विभासि नित्यं धियः प्रदाता गणनाथ एकस्तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्यास्
तमेकदन्तं शरणं व्रजामः त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः तदाज्ञया भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्यः स्वतीर्थसंस्थश्च कृतः समुद्रस्तमेकदन्तं शरणं व्रजामः यदाज्ञया देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यं यदाज्ञया शैलगणाः स्थिरा वै तमेकदन्तं शरणं व्रजामः यदाज्ञया शेषधराधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः यदाज्ञया वाति विभाति वायुर्यदाज्ञयाग्निर्जठरादिसंस्थः यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजामः यदन्तरे संस्थितमेकदन्तस्तदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं यस्तमेकदन्तं शरणं व्रजामः सुयोगिनो योगबलेन साध्यं प्रकुर्वते कः स्तवनेन स्तौति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः गृत्समद उवाच एवं स्तुत्वा गणेशानं देवः समुनयः प्रभुं तूष्णीं भावं प्रपद्येव नन्द्रतुर्हर्षसंयुताः सतानुवाच प्रीतात्मा देवर्षीणां स्तवेन वै एकदन्तो महाभागो देवर्षीन् भक्तवत्सलः एकदन्त उवाच स्तोत्रेणाहं प्रसन्नोऽस्मि सुरः शर्षिगणः किल वरदम्भो वृणतु वो दास्यामि मनसीप्सितं भवत्कृतं मदीयं यत् स्तोत्रं प्रीतिप्रदं च तत् भविष्यति न सन्देहः सर्वसिद्धिप्रदायकं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वं कलत्रं धनधान्यकं गजास्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवं भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं मारणोच्चाटनादीनि राज्यबन्धादिकं च यत् पठतां शृण्वतां नृणां भवेच्च बन्धहीनताम् एकविंशतिवारं यः श्लोकानेवैकविंशतीन् पठेच्च हृदि मां स्मृत्वा दिनानि त्वेकविंशतिः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत् असाध्यं साधयेन मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हरतासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते
सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं विनपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अथ श्री हरिद्रा गणेश कवचम् ईश्वर उवाच शृणु वक्ष्यामि कवचम् सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुग्मं नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च युदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातु गुह्यदेशे ममारुणः व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्ये रसदालापैर्
यत्रायुर्व्ययतामियात्। श्री एकदन्त शरणागते स्तोत्र। श्री गणेशाय नमः। देवर्षय ऊचुः सदात्मरूपं सकलादिभूत ममायिनं सोऽहमचिन्त्य बोध अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रूपमयं गणेशमभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य दरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः। समाधिसंस्थं हृदि योगिनां यं प्रकाशरूपेण विभातमेतं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विलासयुक्तां प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजामः। त्वदीयवीर्येण समर्थभूता स्वमायया संरचितं च विश्वं तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजामः। स्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमत्यन्तमजं त्रिसंस्थं तमेकदन्तं शरणं व्रजामः। ततः स्वया प्रेरितनादकेन सुसुप्तिसंज्ञं रचितं जगद्वै समानरूपं युवयत्र संस्थं तमेकदन्तं शरणं व्रजामः। तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तं अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं स्वसात्विकं स्वप्नमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः। तदेव स्वप्नं तपसा गणेश सुसिद्धरूपं विविधं बभूव सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया तेन त्वया हृदि स्थं तथा सुसृष्टं जगदंशरूपं विभिन्न जाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजामः। तदेव जाग्रद्रजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजामः। तदेव सृष्ट्वा प्रकृतिस्वभावात् तदन्तरे त्वं च विभासि नित्यं धियः प्रदाता गणनाथ एकस्तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्यास्तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः। तदाज्ञया भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्यः स्वतीर्थसंस्थश्च कृतः समुद्रस्तमेकदन्तं शरणं व्रजामः। यदाज्ञया देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यं यदाज्ञया शैलगणाः स्थिरा वै तमेकदन्तं शरणं व्रजामः। यदाज्ञया शेषधराधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः। यदाज्ञया वाति विभाति वायुर्यदाज्ञयाग्निर्जठरादिसंस्थः यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजामः। यदन्तरे संस्थितमेकदन्तस्तदाज्ञया सर्वमिदं विभाति
अनन्तरूपं हृदि बोधकं यस्तमेकदन्तं शरणं व्रजामः। सुयोगिनो योगबलेन साध्यं प्रकुर्वते कः स्तवनेन स्तौति। अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः। गृत्समद उवाच एवं स्तुत्वा गणेशानं देवः समुनयः प्रभुं तूष्णीं भावं प्रपद्येव नन्द्रतुर्हर्षसंयुताः। सतानुवाच प्रीतात्मा देवर्षीणां स्तवेन वै एकदन्तो महाभागो देवर्षीन् भक्तवत्सलः। एकदन्त उवाच स्तोत्रेणाहं प्रसन्नोऽस्मि सुरः शर्षिगणः किल वरदम्भो वृणतु वो दास्यामि मनसीप्सितं भवत्कृतं मदीयं यत् स्तोत्रं प्रीतिप्रदं च तत् भविष्यति न सन्देहः सर्वसिद्धिप्रदायकम्। यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः। पुत्रपौत्रादिकं सर्वं कलत्रं धनधान्यकं गजास्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवं भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं। मारणोच्चाटनादीनि राज्यबन्धादिकं च यत् पठतां शृण्वतां नृणां भवेच्च बन्धहीनताम्। एकविंशतिवारं यः श्लोकानेवैकविंशतीन् पठेच्च हृदि मां स्मृत्वा दिनानि त्वेकविंशतिः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत्। असाध्यं साधयेन मर्त्यः सर्वत्र विजयी भवेत्। नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च। हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिं गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि
तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अथ श्री हरिद्रा गणेश कवचम्। ईश्वर उवाच शृणु वक्ष्यामि कवचम् सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात्। अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः। गणाक्रीडो नेत्रयुग्मं नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये। जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि। गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च युदरे विघ्नहर्ता च लिङ्गके। गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातु गुह्यदेशे ममारुणः। व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घे गणाधिपः। हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः। य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायन्ति तत्क्षणात्। धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च। हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्येरसदालापैर्यत्रायुर्व्ययतामि यात्। श्री एकदन्त शरणागति स्तोत्र। श्री गणेशाय नमः। देवर्षय ऊचुः सदात्मरूपं सकलादिभूत ममायिनं सोऽहमचिन्त्य बोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रूपमयं गणेशमभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य दरं स्वदेस्थं तमेकदन्तं शरणं व्रजामः। समाधिसंस्थं हृदि योगिनां यं प्रकाशरूपेण विभातमेतं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विलासयुक्तां प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै
तमेकदन्तं शरणं व्रजामः त्वदीयवीर्येण समर्थभूता स्वमायया संरचितं च विश्वं तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजामः स्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमत्यन्तमजं त्रिसंस्थं तमेकदन्तं शरणं व्रजामः ततः स्वया प्रेरितनादकेन सुसुप्तिसंज्ञं रचितं जगद्वै समानरूपं युवयत्र संस्थं तमेकदन्तं शरणं व्रजामः तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तं अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं स्वसात्विकं स्वप्नमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः तदेव स्वप्नं तपसा गणेश सुसिद्धरूपं विविधं बभूव सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजामः त्वदाज्ञया तेन त्वया हृदि स्थं तथा सुसृष्टं जगदंशरूपं विभिन्न जाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजामः तदेव जाग्रद्रजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजामः तदेव सृष्ट्वा प्रकृतिस्वभावात् तदन्तरे त्वं च विभासि नित्यं धियः प्रदाता गणनाथ एकस्तमेकदन्तं शरणं व्रजामः त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्यास्तमेकदन्तं शरणं व्रजामः त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः तदाज्ञया भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्यः स्वतीर्थसंस्थश्च कृतः समुद्रस्तमेकदन्तं शरणं व्रजामः यदाज्ञया देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यं यदाज्ञया शैलगणाः स्थिरा वै तमेकदन्तं शरणं व्रजामः यदाज्ञया शेषधराधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः यदाज्ञया वाति विभाति वायुर्यदाज्ञयाग्निर्जठरादिसंस्थः यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजामः यदन्तरे संस्थितमेकदन्तस्तदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं यस्तमेकदन्तं शरणं व्रजामः सुयोगिनो योगबलेन साध्यं प्रकुर्वते कः स्तवनेन स्तौति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः गृत्समद उवाच एवं स्तुत्वा गणेशानं देवः समुनयः प्रभुं तूष्णीं भावं प्रपद्येव नन्द्रतुर्हर्षसंयुताः सतानुवाच प्रीतात्मा देवर्षीणां स्तवेन वै एकदन्तो महाभागो देवर्षीन् भक्तवत्सलः एकदन्त उवाच स्तोत्रेणाहं प्रसन्नोऽस्मि सुरः शर्षिगणः किल वरदम्भो वृणतु वो दास्यामि मनसीप्सितं भवत्कृतं मदीयं यत् स्तोत्रं प्रीतिप्रदं च तत्
भविष्यति न संदेहः सर्वसिद्धिप्रदायकम् यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वं कलत्रं धनधान्यकं गजास्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवं भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं मारणोच्चाटनादीनि राज्यबन्धादिकं च यत् पठतां शृण्वतां नृणां भवेच्च बन्धहीनताम् 21 यः श्लोकानेवैकविंशतीन् पठेच्च हृदि मां स्मृत्वा दिनानि त्वेकविंशतिः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत् असाध्यं साधयेन मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च। हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अथ श्री हरिद्रा गणेश कवचम् ईश्वर उवाच शृणु वक्ष्यामि कवचम् सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्ये रसदालापैर्यत्रायुर्व्ययतामि यात्। श्री एकदन्त शरणागति स्तोत्र। श्री गणेशाय नमः। देवर्षय ऊचुः सदात्मरूपं सकलादिभूत ममायिनं सोऽहमचिन्त्य बोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रूपमयं गणेश मभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः। समाधिसंस्थं हृदि योगिनां यं प्रकाशरूपेण विभातमेतं
सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विलासयुक्तां प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजामः। त्वदीयवीर्येण समर्थभूता स्वमायया संरचितं च विश्वं तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजामः। स्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमत्यन्तमजं त्रिसंस्थं तमेकदन्तं शरणं व्रजामः। ततः स्वया प्रेरितनादकेन सुसुप्तिसंज्ञं रचितं जगद्वै समानरूपं युवयत्र संस्थं तमेकदन्तं शरणं व्रजामः। तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तं अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं स्वसात्विकं स्वप्नमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः। तदेव स्वप्नं तपसा गणेश सुसिद्धरूपं विविधं बभूव सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया तेन त्वया हृदि स्थं तथा सुसृष्टं जगदंशरूपं विभिन्न जाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजामः। तदेव जाग्रद्रजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजामः। तदेव सृष्ट्वा प्रकृतिस्वभावात् तदन्तरे त्वं च विभासि नित्यं धियः प्रदाता गणनाथ एकस्तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्यास्तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः। तदाज्ञया भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्यः स्वतीर्थसंस्थश्च कृतः समुद्रस्तमेकदन्तं शरणं व्रजामः। यदाज्ञया देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यं यदाज्ञया शैलगणाः स्थिरा वै तमेकदन्तं शरणं व्रजामः। यदाज्ञया शेषधराधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः। यदाज्ञया वाति विभाति वायुर्यदाज्ञयाग्निर्जठरादिसंस्थः यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजामः। यदन्तरे संस्थितमेकदन्तस्तदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं यस्तमेकदन्तं शरणं व्रजामः। सुयोगिनो योगबलेन साध्यं प्रकुर्वते कः स्तवनेन स्तौति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः। गृत्समद उवाच एवं स्तुत्वा गणेशानं देवः समुनयः प्रभुं तूष्णीं भावं प्रपद्येव नन्द्रतुर्हर्षसंयुताः सतानुवाच प्रीतात्मा देवर्षीणां स्तवेन वै एकदन्तो महाभागो देवर्षीन् भक्तवत्सलः। एकदन्त उवाच
स्तोत्रेणाहं प्रसन्नोऽस्मि सुरः शर्षिगणः किल वरदम्भो वृणतु वो दास्यामि मनसीप्सितां भवत्कृतं मदीयं यत् स्तोत्रं प्रीतिप्रदं च तत् भविष्यति न सन्देहः सर्वसिद्धिप्रदायकं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वं कलत्रं धनधान्यकं गजास्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवं भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं मारणोच्चाटनादीनि राज्यबन्धादिकं च यत् पठतां शृण्वतां नृणां भवेच्च बन्धहीनताम् 21 यः श्लोकानेवैकविंशतीन् पठेच्च हृदि मां स्मृत्वा दिनानि त्वेकविंशतिः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत् असाध्यं साधयेन मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च